अभिवादनं दर्शकाः। वार्तावल्याः अभिनवेऽस्मिन् अङ्के भवतां समेषां स्वागतम्। अहमस्मि ऋषिराज पाठकः, मया सह च विद्यते रेखासिंहः। ऋषिराज, अद्य तावत् कैः वैशिष्ट्यवृत्तैः विराजते वार्तावली? अद्यतनाङ्के प्रबन्धननिष्णातेन प्रौद्योगिकी प्रोद्भासितेन बी महादेवेन समं सुखदसंवादः, स्पर्धागीतनिर्णयः, नूतनगीतोद्घोषणं च वैशिष्ट्यं भजन्ते। किम् एतावदेव? किम् इतोपि अपेक्ष्यते? आम्, नूनम् अपेक्षा तु मानवस्य निसर्गप्रवृत्तिः। परम् उत्तमवृत्तव्यक्तयः स्वकर्ममात्रप्रवृत्तयः नापेक्षाम् ईहन्ते, तेषाम् अपेक्षायाम् उपेक्षा एव परिलक्ष्यते। कथमिव? श्रूयतां तावत् अनेन सुभाषितवचनेन। अपेक्षन्ते न च स्नेहं न पात्रं न दशान्तरम् सदा लोकहिते युक्ताः रत्नदीपा इवोत्तमाः। जिस प्रकार एक रत्नदीप को किसी स्थान को प्रकाशित करने के लिए न तो तेल, न तेल पात्र और न बाती की आवश्यकता होती है, उसी प्रकार सदैव लोकहित के कार्यों को संपन्न करने में समर्पित श्रेष्ठ व्यक्ति भी इन कार्यों के प्रतिफल के रूप में न आदर की अपेक्षा करते हैं, न सहायता करने में कोई भेदभाव करते हैं और न अपनी स्थिति का विचार करते हैं और समाज को लाभान्वित करते हैं। Just as a self-illuminating jewel, lamp does not need any oil or wick to glow and illuminates the surroundings. Similarly, true saints do not need respect and resources in return and keep on serving. कामम लोकहितप्रवृत्तानां न स्यादपेक्षा वाञ्छा, परं ते स्वीयाचरणैः लोके विश्रुताः भवन्त्येव। आम्, सत्यम्। वार्तामुखेनैव तेषां परिचयः, घटनाक्रमाश्च विश्वमञ्च प्रपञ्चं स्पृशन्ति। तर्हि क्रियतां तावत् वार्तानां प्रवाहावगाहनम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना नेपाल प्रधानमन्त्रिणा पुष्पकमलदहल प्रचण्डेन च नवदिल्ल्याम् उभयपार्श्विक सम्भाषणं विहितम्। देशद्वयमध्ये आधारिक संरचना, भूमार्ग, भूकम्प पुनर्निर्माण क्षेत्रेषु महत्वपूर्ण सन्धयः हस्ताक्षरिताः। अरुणाचलप्रदेशे कांग्रेस्दलीयः 43 विधायकाः, 2 निर्दलीयौ विधायकौ च पीपल्स पार्टी ऑफ अरुणाचल दले प्रविष्टाः। एषु विधायकेषु वर्तमान मुख्यमन्त्री पेमा खाण्डुश्चापि अन्यतमः। केन्द्रीय मन्त्रिमण्डलेन वस्तु सेवा कर परिषदः विरचनम् अनुमतम्। अस्य मासस्य 22-23 च दिवसयोः वस्तु सेवा कर परिषदः प्रथमोपवेशनं भविष्यति। केन्द्रीय वित्तमन्त्री अस्याः परिषदः अध्यक्षं निर्वक्ष्यति। राज्यानां मन्त्रिणश्च परिषत् सदस्याः भविष्यन्ति। कावेरी जलसम्भाजन विवाद प्रकरणे सर्वोच्च न्यायालयेन कर्णाटक प्रशासनमादिष्टं यत् आगामि मंगलवासरं यावत् तमिलनाडु राज्याय प्रतिदिनं 12,000 क्यूसेक्स् मितं जलं प्रदद्यात्। न्यायालयस्य आदेशानन्तरं राज्यद्वये हिंस्रघटनाः दुरापन्नाः। गृहमन्त्रालयस्य राजभाषा विभागेन राष्ट्रपतिभवने हिन्दी दिवस समारोहः समायोजितः। समारोहेऽस्मिन् राष्ट्रपतिना प्रणब मुखर्जिना हिन्दी भाषायै प्रशस्यकार्यार्थं पुरस्काराः वितरिताः। केन्द्रीय गृहमन्त्री राजनाथ सिंहः कार्यक्रमस्य आध्यक्षं निरवहत्। देशस्य प्रतिष्ठापूर्ण पद्म पुरस्कारेभ्यः नामाङ्कनविषयिणी प्रक्रिया ऑनलाइन इति अन्तर्जाल समन्विता संवृत्ता। एतदतिरिच्य पद्म अवार्ड्स इति अमुना अन्तर्जालीय फलकेन 54-2019 षोडशोत्तर-2000 घोषितानां पद्म पुरस्काराणां इंटरएक्टिव डैशबोर्ड इति संजालीय संवादी पट सौविध्यमपि प्रवर्तितमस्ति। दिल्ल्यां राष्ट्रिय राजधानी क्षेत्रेषु च डेंगू, मलेरिया, चिकनगुनिया रोगपीडिताः बहवो रुग्णाः परिज्ञाताः। राजधान्यां दिल्ल्याम् इदानीं यावत् चिकनगुनिया रोगेण 25 जनाः कालग्रासीकृताः, 2000 परित्रस्ताः सूच्यन्ते। उपभोक्तृमूल्यसूचकाङ्काधारेण मूल्यवृद्धिमितिः प्रतिशतं 5 संवृत्ता अस्ति। साम्प्रतं तु द्विदलानां शाकान्नानां च मूल्यापचितिः महार्घतायाम् अपचयकरी सिद्धा अस्ति। केरलीयम् ओणमिति प्रमुखपर्व सम्पूर्णदेशे हर्षोल्लासेन आमानितम्। ओणम् उत्सवः नूतन शस्योद्भव प्रसंगे आमान्यते।
दूरदर्शनेन स्वीयः 57 स्थापनादिवससमारोहः समायोजितः। अवसरेऽस्मिन् दूरदर्शनेन सत्यं शिवं सुन्दरम् इति शीर्षकम् अङ्गीकृत्य विविधाः सांस्कृतिककार्यक्रमाः अनुष्ठिताः। यद्यपि संस्कृतस्य ज्ञानेन विज्ञानेन वा समेऽपि परिचितप्रायाः, तथापि साम्प्रतिके युगे संस्कृतस्य प्रासङ्गिकता प्रश्नचिह्नाङ्कितैव लक्ष्यते। नहि यदि संस्कृतस्य ज्ञानं सम्प्रति प्रासङ्गिकं न भविष्यत् तर्हि कथङ्कारं प्रतिष्ठितेषु प्रौद्योगिकीसंस्थानेषु तदध्ययनम् अभविष्यत्। सत्यं वदसि। अद्य वयमपि भारतीयप्रौद्योगिकीसंस्थानेषु संस्कृताध्ययनविषये अस्माकं दर्शकानां परिचयं कारयामः। अध्यापकः अस्ति, अध्यापकाः सन्ति। स्वागतार्हम् अवधेयं च इदं यत् भारतीयप्रौद्योगिकीसंस्थानेषु संस्कृतभाषायाः अनौपचारिकम् अध्यापनम् आरब्धम्। छत्रम् अस्ति। सर्वप्रथमं तु पटनास्थे भारतीयप्रौद्योगिकीसंस्थाने अस्यारम्भः अभवत्। ततश्च वाराणसीस्थे BHU वर्तिनी भारतीयप्रौद्योगिकीसंस्थानेऽपि अभियान्त्रिकी छात्रेभ्यः अनौपचारिकस्तरे एव संस्कृतस्य अनौपचारिकम् एकवर्षात्मकम् अध्ययनम् आरब्धमस्ति। दीपः कुत्र अस्ति? दीपः हस्ते अस्ति। छात्राः प्रकोष्ठे सन्ति। एवम् एतादृशेषु संस्थानेषु शनैः सम्पद्यमानं भविष्यमाणं च संस्कृतस्य विभिन्नस्तरीय अध्ययन अध्यापनं संस्कृतनिष्ठज्ञानेन सह विज्ञानमपि कालानुगुणम् आविष्कुर्यात् इति साध्यसिद्धिः समाकल्यते। इस अनौपचारिक संस्कृत संस्थान का मुख्य उद्देश्य ये था कि हमारे छात्र संस्कृत जानें और संस्कृत पढ़ें और संस्कृत में बोलें। किमधिकं संज्ञानम् आज्ञानं विज्ञानं प्रज्ञानम् इत्यादिकं घोषमनुसृत्य संस्कृतस्य ज्ञानविज्ञानमयो निधिः साम्प्रतिकमपि ज्ञानविज्ञानम् अन्योन्यभावेन समुपकुर्यात् इति सन्तिष्ठेत मतिः ज्ञानिनां विज्ञानिनां च। वार्ताकक्षीयवृत्तं DD न्यूज़। वने किम् अस्ति? वृक्षाः सन्ति। अयि दर्शकाः, ज्ञानागारं संस्कृतमिदम् अतो विश्वस्मिन्नपि विश्वे अस्याः भाषायाः एतदन्तर्निहितानां च विषयाणाम् अध्ययनाध्यापने विविधासु शिक्षाधारासु प्रचलिते स्तः। वार्तावल्याम् अस्माभिः ईदृग्विधैः विद्वद्भिः सह संवादो विधीयते, ये संस्कृतेतरक्षेत्रीयाः अपि संस्कृतमहिमानम् अवगम्य एतदध्ययने प्रवृत्ताः सन्ति। संवादानाम् अस्यां शृङ्खलायाम् अद्य प्रौद्योगिकीप्रबन्धनविषयाध्येता B महादेवनः अस्माकं मध्ये वर्तते। वार्तावल्याः साक्षात्कारसरण्याम् अद्य आचार्य B महादेवनवर्यः समागतः। आचार्य, भवतां स्वागतं वर्तते। भवान् तत्र प्रौद्योगिकीक्षेत्रतः पुनश्च प्रबन्धनक्षेत्रतः सम्प्रति संस्कृतक्षेत्रतः अपि। तर्हि एतेषु क्षेत्रेषु क्रमिकप्रवृत्तिः कथं जाता भवदीया? प्रथमतया मम प्रवेशः प्रबन्धकशास्त्रे एव अभवत्। किमर्थम् इत्युक्ते अहं BE इति वदन्ति, ब्याचलर् आफ् इञ्जिनियरिङ्ग् पदवीं स्वीकृत्य अनन्तरं मम मनसि आसीत् प्रबन्धकशास्त्रे किमपि करणीयमिति। तस्मात् मैनेज्मेण्ट् विषये इतोपि अधिकम् अध्ययनं कृत्वा संशोधनमपि प्रबन्धकक्षेत्रे एव मया कृतं। तदेव मम प्रथमः प्रवेशः। द्वितीयः तु संस्कृतक्षेत्रे। द्वितीय इत्युक्ते मम अत्यधिकतया संस्कृतज्ञानं न आसीत्। संस्कृतक्षेत्रे कदापि प्रवेशः अपि न आसीत्। यदा अहं संशोधनं कुर्वन् आसम् IIT मद्रास् मध्ये, तदा संस्कृतभारत्याः सम्पर्कः अभवत्। तत्र संस्कृतक्षेत्रे किं कुर्वन्ति इति मम मनसि किम् अत्र कुर्वन्ति इति वयं पश्यामः इति तादृशदृष्ट्या अहं गतवान्। परन्तु 10 दिनेषु संस्कृतभाषायाः मम मनसि या कल्पना आसीत्
तत्सर्वं दूरीकृतः अभवत्। अन्यथा मम मनसि चिन्तना अभवत् संस्कृतभाषा अति सुलभा उत्तमा भाषा, भारतीयसंस्कृत्याः विषयाः सर्वे संस्कृतभाषाद्वारा एव प्राप्तुं शक्नुमः इति स्पष्टतया मया ज्ञातं। तादृशमेव मम संस्कृतप्रवेशः अभवत्। तत्र विविधक्षेत्रसम्बद्धाः ये वर्तन्ते प्रतिष्ठापूर्णाः जनाः तेपि श्रीमद्भगवद्गीतां प्रेरणागारत्वेन वदन्ति। तर्हि भगवद्गीतायां प्रबन्धकौशलमपि प्राप्तुं शक्यते? अत्यधिकमस्ति तत्र। भगवद्गीतायां भिन्नभिन्नविषयाः चर्चाः अभवत्, तथापि मूल उद्देशः तु एतस्य अर्जुनस्य विषादस्य अपाकरणीयम् इति। इत्युक्ते प्रबन्धकक्षेत्रे तादृशविषयाः अत्यधिकाः सन्ति इति कारणेन प्रबन्धकक्षेत्रे भगवद्गीतायाः उपयोगः भवति इति मम अभिप्रायः आसीत्। तेन दृष्ट्या एव अहम् एतत् सर्वं किञ्चित् अन्वेषणमपि कृतवान्। तत्र लीडर्शिप् विषये यदि वयं वदामः, मोटिवेशन् विषये वदामः, अन्यत् भिन्नभिन्नविषयाः सन्ति, सर्वं तत्र अस्ति इति मया इदानीं सम्यक् ज्ञातं। तस्मात् प्रबन्धकक्षेत्रे भगवद्गीतायाः अतीव प्रयोजनं भवति। तत्र भिन्नभिन्नविषयाः विशेषतया अस्माभिः उपयुज्य तस्य फलमपि प्राप्तुम् अवकाशः लभ्यते एव। जी, प्रशासनस्य विविधपरामर्शदातृसमितिषु अपि भवतः समादृता स्थितिः वर्तते। तत्र संस्कृतसम्बद्धाः विशिष्टाः तत्र विरोधिन्यः परिस्थितयः अपि भवेयुः, भवता अनुभूताः अपि स्युः। तत्र तासां स्थितीनाम् अपाकरणाय के विशिष्टपरामर्शाः परिपालनीयाः? तेषां मनसि संस्कृतस्य तथा संस्कृत्याः कीदृशस्य दृष्टिः अस्ति, कीदृशस्य पर्स्पेक्टिव् इति वदन्ति, तत्रैव परिवर्तनीयः भवितव्यमस्ति। यदा वर्षचतुष्टयं पूर्वं मया उक्तम् अहं भगवद्गीताम् उपयुज्य प्रबन्धकछात्राणाम् एकम् एक्टिव् कोर्स् करिष्यामि इति, तदा एतादृशस्य कल्पना आसीत् जनानां मनसि। एतत् यदि अहं स्पष्टीकृत्य कोर्स् औट्लैन् इत्यादिकं विस्तरेण उल्लेख्य एतत् वयं प्रदर्शयामः, सर्वे बहु प्रोत्साहेन तस्य अङ्गीकारं कृतवन्तः। तस्मात् तत्र दृष्टिपरिवर्तनस्य प्रयत्नः आवश्यकः। विद्यया रक्षिता संस्कृतिः सदा, संस्कृतेर्मानवाः संस्कृताः भूरिदाः इति समुद्घोषोऽयं वर्तते चिन्मयविश्वविद्यालयस्य कुलपतिरपि भवान् यत्रत्यः। वस्तुतः तत्र विश्वविद्यालयस्य अस्य समुद्घोषस्य तत्र कीदृग्विशिष्टं लक्ष्यं वर्तते? यदि भारतदेशे वयं पश्यामः, तत्र विश्वविद्यालयाः द्विधाः भवन्ति। एकः अस्मत्सदृशाः AIM, IIT, मेडिकल् कालेज् अस्ति, इंजिनियरिङ्ग् कालेज् अस्ति, नूतनः। एते सर्वे आधुनिकक्षेत्रे उद्योगप्राप्त्यर्थं किम् आवश्यकं केवलं तत् पाठयन्ति। एतत्तु एकः गणः अस्ति। अन्यः गणः, एतत् रैट् एक्स्ट्रीम् अत्र वामभागे वयं स्थापयामः। दक्षिणभागे यदि वयं पश्यामः, तत्र संस्कृतविश्वविद्यालयः इति वक्तुं शक्नुमः। इत्युक्ते तत्र संस्कृत्याः विषये घोषयन्ति, पाठयन्ति, संशोधनम् इत्यादि कुर्वन्ति। परन्तु ये छात्राः ततः उत्तीर्णाः भवन्ति, तेषां सामाजिके सहजतया अन्यक्षेत्रे कार्यं कर्तुम् अवकाशः न परिकल्पितः अस्ति। मैन् स्ट्रीमिङ्ग् इति वदन्ति आङ्ग्लभाषायां। मैन् स्ट्रीम् कर्तुं बहु कष्टं भवति। तस्मात् अस्मिन् विश्वविद्यालये संस्कृतछात्राणां भारतीयसंस्कृत तथा संस्कृतिविषये उत्तमरीत्या अस्माभिः शिक्षणं दातव्यं। युगपत् आधुनिक भिन्नभिन्नक्षेत्रेषु तेषां सहजतया उद्योगप्राप्त्यर्थं तदर्थं कीदृशस्य कौशलम् आवश्यकं तत्सर्वम् अस्माभिः तत्रापि करणीयम् इति एकः अंशः। द्वितीयः अंशः, अत्र चिन्मयानन्दजी महाराज तैः वारं वारम् उक्तमस्ति, we should connect pandit to public इति वदन्ति। ईस्ट टू वेस्ट, कनेक्ट साइंस टू स्पिरिचुअलिटी इति बहुधा तैः उक्तमस्ति। द्वयोः सामञ्जस्यं तस्य मध्ये अस्माभिः आगन्तव्यमस्ति। वस्तुतः भवान् संस्कृतभारती संस्कृतसंवर्धनप्रतिष्ठानादिसंस्थाभिरपि सम्बद्धः। तत्र आसां संस्थानां वर्तते संस्कृतक्षेत्रे कियत् प्रासङ्गिकत्वं? मम इदानीम् अहं भवतः सह किञ्चित् संस्कृते सम्भाषणं करिष्यामि इति एतस्य मुख्यकारणः संस्कृतभारती एव। अहं संस्कृतज्ञः न आसम्, संस्कृतप्रवेशः अपि न अभवत्। इत्युक्ते किमर्थम् एतद् वदामि इत्युक्ते
संस्कृतं संस्कृति इति विषयद्वयमस्ति। संस्कृति वस्तु इति यदि वयं वदामः, संस्कृतं तस्य पात्रम् इति अस्माभिः वक्तव्यं। पात्रस्य रक्षणं विना वस्तोः रक्षणं न भवति। तस्मात् संस्कृतभारती संस्थानस्य मुख्य उद्देशः पात्रस्य पोषणं वयं कुर्मः। एवं भाषायाः ज्ञानं, भाषायाः विषये अस्माभिः मनसि अन्यथा ये कल्पना अस्ति एतत् सर्वं निवारणीयं। संस्कृतामृता, संस्कृता कठिना इत्यादि एतत् सर्वं यदि वयं निष्कासयामः, ते स्वयं प्रयत्नं कृत्वा संस्कृतस्य उपयोगं, संस्कृतस्य अग्रे गन्तुमपि अधिप्रोत्साहेन अग्रे गच्छन्ति इति मम अभिप्रायः। तादृशस्य कार्यं ते कुर्वन्तः इति मम अभिप्रायः। महोदय, दूरदर्शनकेन्द्रं प्रति समागमनाय पुनश्च साक्षात्कारप्रदानाय वस्तुतः बहवो धन्यवादाः भवत्कृते व्याहरामि अहम्। ऋषिराज, सत्यमेव उदीरितं महादेवन महोदयेन यत् संस्कृतं कठिनम् इति अयं भ्रमः दूरीकर्तव्यः। आम्, एतदर्थमेव वार्तावल्यां सरलसंस्कृतशिक्षणसङ्कल्पना पदमादधाति। तर्हि अविलम्बं चलामः संस्कृतकाठिन्यविषयकं भ्रमम् अपाकर्तुं सरलसंस्कृतशिक्षणं प्रति। नमस्कारः। अद्य पुनः वार्तावल्याः संस्कृतशिक्षणकक्षायां भवतीनां च हार्दं स्वागतम्। आदौ पूर्वपठितपाठस्य पुनरावृत्तिः। अहं मुखेन वदामि, अहं कर्णेन शृणोमि, अहं कलमेन लिखामि। भवती अत्र आगच्छतु। फरहाना छात्रा, फरहाना छात्रा। भवती अत्र आगच्छतु। एषा चञ्चला, चञ्चला शिक्षिका, छात्रया सह शिक्षिका। कया सह शिक्षिका? छात्रया सह शिक्षिका। भवती अत्र आगच्छतु। भवती अत्र आगच्छतु। छात्राभिः सह शिक्षिका। भवान् अत्र आगच्छतु। एषा रत्ना, एषा छात्रः, एषः छात्रेण सह शिक्षकः। केन सह शिक्षकः? छात्रेण सह शिक्षकः। अत्र आगच्छतु। कः सह शिक्षकः? छात्रेण सह शिक्षकः। एषा माला, माला पुष्पैः शोभते, मालया सूर्यप्रकाशः विभाति, मालया सूर्यप्रकाशः विभाति। भवान् अपि अत्र आगच्छतु। भवान् अपि अत्र आगच्छतु। मालाभिः, मालाभिः, काभिः? मालाभिः। अहं चषकेन जलं पिबामि, अहं चषकैः जलं पिबामि, अहं चषकैः जलं पिबामि। अहं चमसेन रसं पिबामि, अहं चमसेन रसं पिबामि। अहं लेखन्या लिखामि, अहं लेखनीभिः, लेखनीभिः लिखामि। मया सह सूर्यप्रकाशः, अस्माभिः सह सूर्यप्रकाशः, भवता सह सूर्यप्रकाशः, भवद्भिः सह सूर्यप्रकाशः। कः सह सूर्यप्रकाशः? अस्माभिः सह सूर्यप्रकाशः। बहु शोभनम्। एषा पूजा, मया सह पूजा, मया सह पूजा, भवत्या सह पूजा, भवतीभिः सह पूजा अस्ति। काभिः सह पूजा अस्ति? अस्माभिः सह पूजा अस्ति। सूचिका समयं ज्ञापयति, सूचिका समयं ज्ञापयति। घटी घटी सूचिकाभिः समयं ज्ञापयति, घटी काभिः समयं ज्ञापयति? बहु शोभनं, बहु शोभनम्। एषा पत्रिका, एका पत्रिका, तिस्रः पत्रिका, पत्रिकाभिः सह पुस्तकं, काभिः सह पुस्तकं? वार्ता, वार्तापत्रे सह पत्रिका। कः सह पत्रिका? फलम्, एकं फलं। कन्दुकः सह फलं, कः सह फलं? अहं कन्दुकेन क्रीडामि, अहं कन्दुकः क्रीडामि। बहु शोभनम्। अधुना एकं गीतम्। अम्बा बालकैः सह सार्धं बालिकाभिः, शिशवः मातृभिः सह, बाला पितृभिः सह,
अनुजा अग्रजे सह सार्धम अग्रजाभिः वदन्तु देववाणीं पठन्तु संस्कृतं ते पितरः कुमारे सह सार्धं कुमारीभिः छात्रा शिक्षकै सह सार्धं शिक्षिकाभिः भवन्तः भवद्भिः सह भवतीभिः भवत्यः वदन्तु देववाणीं वदन्तु देववाणीं। सम्प्रति कक्षेयं सम्पन्नः आगामी सप्ताहे पुनः समागमिष्यामः। तावत्पर्यन्तं नमस्कारः। ऋषिराज, भवता पूर्वमेव सूचितम् आसीत् यदद्य स्पर्धागीतपरिणामः घोषयिष्यते। आम्, नूनमेव स्पर्धागीतानुवादकानां संख्या अस्मभ्यं प्रोत्साहनकरी सिद्ध्यति। परिणामविषये विगतस्पृहाः इव अनुवादकाः अनुवादान् प्रेषयन्ति। नूनं रत्नदीपमिव उत्तमाः सन्ति अस्मदीयदर्शकाः। दर्शकाः अस्मात् खफा अर्थात् रुष्टा न स्युः इति विचिन्त्य सपदि एव परिणामो घोषणीयः। आम् आम्, अद्यतन विजेतास्ते शुभतान्वितः परास्नातकः दिल्ल्याः शुभम् इत्याख्यः। सावर्तते कुपिता हिता नयनं निजं वरति प्रिये कथयामि न करवाणि किं नु विहास सावयते प्रिये सावर्तते कुपिता हिता नयनं निजं वरति प्रिये सचंचला नरोदिनी एवन्नु कटुषते प्रिये ते अयं विचारकः उपनीहि मां मे सुस्मिते मे त्वयि न कापि विगर्हणा जल्पसि नु एवमेव कुपिता हिता नयनं निजं वरति प्रिये शुभं शुभाशंसनानि। नूतनं स्पर्धागीतं सूचयतु। तदेव सूचयामि। हमें आजादी बिना खड्ग बिना ढाल साबरमती के संत तूने कर दिया कमाल। दे दी हमें आजादी बिना खड्ग बिना ढाल साबरमती के संत तूने कर दिया कमाल। गीतस्यास्य गेयतानुकूलमौलिकानुवादप्रेषणाय अन्तिमावधिरस्ति अस्यैव मासस्य 26 दिनाङ्कः। निर्णयोद्घोषणं च तदनु अक्टोबर् मासस्य प्रथमदिवसे विधास्यते। सज्जीभवन्तु भवन्तः। दर्शकाः, इदानीं च वेलास्ति अस्माभिः सह भवतां संवादस्थापकानां पत्राणां विमर्शस्य। उत्तराखण्डस्य नैनीतालतः हेमन्त जोशी लिखति, वार्तावली प्रसारणम् अद्वितीयं कार्यं संस्कृतजगति। वार्तावली कार्यक्रमे संलग्नाः समेऽपि संस्कृतसंरक्षकसुधीयः अभिनन्दनीयाः। ये हि महता परिश्रमेण वार्तावल्यां संस्कृतविषयकं समाचारादिकं प्रसार्य संस्कृतानुरागिणां ज्ञानवर्धनं कारयन्ति। कामयेऽहम् अचिरमेव भारत सर्वकारेण डीडी संस्कृत समाचार वाहिनी समारप्स्यते।
भवदीय स्नेहरागरञ्जितानि इमानि भावपूर्णपत्राणि अनुदिनं संख्यात्मक वृद्धिम् अधिगच्छन्तु इत्येव कामयन्तः सकलेभ्यश्च निरामय जीवनं कामयन्तु वयं सम्प्रति प्रयामः आगामि सप्ताहे पुनरागमनाय। नमस्कारः, शुभं भवतु। पुष्पकं सुगन्धितं निशं भवेद्धिरञ्जितं ते केशकासो मयि भवेत् त्वं विसङ्गमा प्रिये नभस्य छायिका तले प्रीतिरियम् औषधं भवेत् स्नेहसिनु एवमेव ओ सावर्तते कुपिता हिता नयनं निजं वरति प्रिये